ओ क्ल ग्लौ गंग गणपत नम वरभरदर्वजनमेव यहा ओं ऐं भ्रीं श्री श्रीमात्रेय नम शिवश्यून ओं नम शिवय ओ ओम श्री गुरभ्यो नम मुगिज्ल वेणुगोपालदत्तात्रेय युवामिनी नोम श्राम ऊं ओं श्राम धम ध्रम ग्ल ओम नम शिवाय वेणुदत्तात्रेय नम ओम मई द्रव्रूँ श्री वेणुदत्तल्य नमः ॐ ह्रीं रां ह्रीं रां विष्णुशक्तये नमः कमलाल श्रीमेरुचक्रमा नम ॐ श्रीमात्रे नमो श्रीविष्णवे नमः ॐ हयग्रीवाय नमः श्रीलक्ष्मी हयग्रीवपञ्चरत्नम् ज्ञानंदम कलिगलुष महातुवातुनामा सीमातीताूम मम हदना देवता धावि याता मध्यम प्रमल श्रद्धरा दुग्धराशि मेरा सराज राज प्रभुति नुति पदम संपदं संविदत्तम सारा स्फटिक मणि सुधाहार हाराभिराम रामरत्नाब्दिक कन्या गुजलि कुच परिरम्भ मान्यान्यार्हदास्य प्रणतत प्रणततति परित्राणसत्रात्तदीक्षा दक्षा साक्षात्कृतैषा सपदि अयमुखो देवता सावतान्नः अन्तर्द्वान्तस्य कल्यम् निगमहृद कल्याणानां गुणानां जलधिमभिनमद्बान्धवं स इन्धवास्य सुभ्राजमानं ददतमरिधरो पुस्तकं हस्तकं जैः भद्रां व्याख्यानमुद्रामपि हृदि ुदारम् सधारम् वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटिचाटी निर्यत्न निर्यद्भ्रुणिगणमश्रुवश्रुणीभूतपादां सुजातं श्रीमद्रामानुचार्य श्रुतिशिखर गुरुब्रह्मतन्त्र स्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपुगुरुभिः शश्वदस्वोत्तमाङ्गम् विद्याविद्यानवद्याय धनग करुणासारसारप्रसारात् धीराधाराधरा आमजनी जनी मतां पापनिर्वापयित्री श्री कृष्ण ब्रह्म तंत्रादिम पदकलिजि सम्यमीन्द्र अभितं तत् हेमद्माती भूभ प्रधयतु कुशलं श्री इति श्रीलक्ष्मी हयग्रीवपञ्चरत्नं स्तोत्रं सम्पूर्णम् ॐ हयग्रीवाय नमः ॐ हयग्रीवाय नमः ॐ हयग्रीवाय नमः ॐ हयग्रीवाय नमः श्रीहयग्रीवकवचम् अस्य श्री हयग्रीवकवचमहामन्त्रस्य हयग्रीवऋषिः अनुष्टुप्छन्दः श्रीहयग्रीवः परमात्मा देवता ॐ श्रीं वागेश्वराय न इति बीजम् ॐ क्लीं विद्याधराय नम इति शक्तिः ॐ सौं वेदनिधये नमो नम इति कीलकं ॐ नमो हयग्रीवाय शुक्लवर्णाय विद्यामूर्तये ओङ्कारायच्युताय ब्रह्मविद्याप्रदाय स्वाहा मम श्रीहयग्रीवप्रसादसित्यर्थे <Sess> नियोगः ध्यानम् कलशाम्बुधि सङ्काशं कमलायतलोचनं कलानिधिकृतावासं कृतावासं कन्निकान्तरवासिनं ज्ञानमुद्राक्षवलयं शङ्खचक्रलसत्करं भूषाकिरण विराजितदिगन्तरं पत्राब्जनिर्गतोद्धाम

ग्राणं गन्धात्मकः पातु वदनं यज्ञसंभवः जिह्वां वागीश्वरः पातु मुकुन्दो दन्तसंहतीः ओष्ठं ब्रह्मात्मकः पातु पातु नारायणोदरं शिवात्मा चिबुकं पातु कपोलौ कमला प्रभुः विद्यात्मा पीठकं पातु कण्ठं नादात्मको मम बुजौ चतुर्भुज पातु करो दैत्येंद्र मदनः ज्ञानात्मा हृदयम् पातु विश्वात्मा तु कुचद्वयम् मध्यमम् पातु सर्वात्मा पातु पीताम्बर कटिं कुच्छिम कुच्छि विश्वो गुष्टिस्त कुष्टिस्त विश्वोमे विश्वो बलि बन्धो बङ्गो बलित्रयम् मना बो हव्यार्दबोदामोदर पा जा मधुसूदन पातु जंघे महाविष्णुभ पा जनादन पादिक्रम पात पाँ पाता पादुर्घरी सर्वांगं सर्व पातु पातु पा रोबाटिशव दातु नाडी गतह पातु भार्याम लक्ष्मी बद्रियमा उत्तरान विश्व गुटुंडे पातु बंधुं सूरेश्वरा मित्रम मित्रात्मक पातु वक्ष्यात्मा जत्रु संभति प्राणान वायव्यात्मक पातु चेत्रम विश्वं बरात्मकः वरुणात्मा रसान पातु योवात्मा हृदगुहांतरम दिवा रात्रं ऋषिकेश पादू सर्वं जगद्गुरुः विषमे संकटे चैवा पातु छेवम करो मम सच्चिदानंद रूपो मे ज्ञानं रक्षतु सर्वदा प्राच्याम रक्षतु सर्वात्मा बोध ज्ञानदीपकः याम्यां बोधप्रद पातो नैऋत्याधिगनप्रभः विद्यानिदिष्टुवारुण्यां वायव्यां जिम्मयो कौवेर्यां विद्वित्ततः पातु वैशन्या ईशान्यां च जगद्गुरुः पातु जगत्स्वामी पात्वारः रक्षाहीनं तु यत्स्थानं रक्षत्वकिलनायकः एवं यस्तशरीरोऽसौ साक्षाद्वागीश्वरो भवे आयुरारोग्यमैश्वर्यम् वक्तृता लात्रेहो हय्रीव प्रसाद कीर्तिम दिव्यं कवचम देवूजित हयग्रीवंत्रे अथर्वेदे मंत्रक पूर्व संहितायाीव कवचं संपूर्ण ओं अयग्रीवाय नमः शुभं भूयात् లోకా సమస్తా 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 సుఖినో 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 భవంతు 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 లోకా లోకా సమస్తోవతు శాంతి శాంతి స్వస్తి ఈ అయగ్రీవ స్తోత్రాలను విన్నట్లయితే విద్యార్థులకు విద్య విద్యోన్నతి కలిగి ఉద్యోగం అభివృద్ధి కలుగుతుంది సర్వ సౌఖ్యాలు కలుగుతాయి సర్వకార్య సిద్ధి కలుగుతుంది ఆయుధారోగ్య సిద్ధి కలుగుతుంది